Hare Krishna. Today we are going to commence a beautiful verse, Gayatri Ramayanam, which contains 24 verses, and each verse contains the letter from Gayatri Mantra. And all the verses are taken from original Valmiki Ramayanam, and one who reads and contemplates on these shlokas will be blessed and will be always happy and peaceful, and he will be devoid of all the sins committed by him. With this brief introduction, we will start learning these shlokas. Each shloka is taken from different kanda. So let us start. First, repeat after me. First shloka is Tapasvadhyaya Tapasvadhyaya Niratam Niratam Tapasvi Tapasvi Vagvidam Vagvidham Varam Varam Naradam Naradam Paripapracha Paripapracha Valmikihi Valmiki Munipungavam. Munipungavam. Short translation. The great sage Valmiki asked Narada, who does penance and reading the Veda of Vedas, and who himself was a great sage as well as an expert over words. For your information, this is taken from first Parva, first chapter, first shloka. So this is the first shloka of Ramayana. So that way it has got significance. So let us learn further joining the letters. Tapasvadhyaya niratam Tapasvadhyaya Niratam Tapasvi Vagvidam Param Tapasvi Vagvidhavaram Naradam Paripapracha Naradam Paripapracha Valmikir Muni Pungavam Valmiki Munipungavam Tapasvadhyaya Niratam Tapasvi Vagvidam Varam Tapasvadhyaya Niratam Tapasvi Vagvidhavaram Naradam Paripapracha Valmikir Muni Pungavam Naradam Paripapracha Valmiki Munipungavam. Purashlo Tapasvadhyaya Niratam Tapasvi Vagvidam Varam Naradam Paripapracha Valmikir Muni Pungavam Tapasvadhyaya Niratam Tapasvi Vagvidhavaram Naradam Paripapracha Valmiki Munipungavam. Let us learn in the tune. The whole Gayatri Ramayanam is set to Bhagavad Gita tune. Most of the shlokas are in Anushtup Chandas, normal tune, and a few shlokas are in Trishtup Chandas, which is set to same Bhagavad Gita Trishtup Chandas tune. Okay, so let us sing this in the tune of Bhagavad Gita. Tapasvadhyaya niratam Tapasvadhyaya niratam Everybody should be now very perfect in Bhagavad Gita tune. Don't take your own tune. Tapasvi Vagvidam Varam Tapasvi Vagvidhavaram Tapasvi Vagvidam Varam Tapasvi Vagvidhavaram
नारदं परिपप्रच्छ नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् वाल्मीकिर्मुनिपुङ्गवम् First and second part together. Tapasvadhyaya niratam tapasvi vagvidamvaram tapasvadhyaya niratam tapasvi vagvidamvaram नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् Entire shloka. Tapasvadhyaya niratam tapasvi vagvidamvaram naradam paripapracha valmikirmunipungavam tapasvadhyaya niratam tapasvi vagvidamvaram naradam paripapracha valmikirmunipungavam Second shloka. जिसके भी यहाँ से आवाज आया वो खुद को पूरा क्लास म्यूट करके रखना. They are not allowed to unmute at all in the class. Saha. Now there are some mistakes in this shloka, so I will read from my place. Hatva Rakshasan Sarvan Yajnagnan. ये थोड़ा मुश्किल है प्रोनाउंसिएशन. रिमेंबर यज्ञ ज्ञान के यज्ञ के बाद जी है वो याद रखो. यज्ञ ज्ञान. ओके तो प्रोनाउंसिएशन मिस्टेक है. यज्ञ ज्ञान रघुनंदनः ऋषिभिः पूजितः. अभी यहाँ मिस्टेक है. तत्र यथा इंद्रः विजयी पुरा. Let us see the translation. That son of the clan of Raghu, by killing all the Rakshasas and protecting the fire sacrifices, was worshipped by the sages, similar to Indra,
when he was victorious. So this shloka is idhar abhi nahi hai, but for information I am telling. Later on we will put this number also here. 1.30.24. 1 refers to Balakanda, 30 refers to 30th chapter, 24 refers to 24th shloka. Let us learn this, breaking into 4 parts. Sahatva rakshasan sarvan Sahatva राक्षसान् सर्वान् यज्ञज्ञान रघुनंदन यज्ञज्ञान् यज्ञज्ञान रघुनंदन रघुनंदनः यज्ञज्ञान् रघुनन्दनः ऋषिभिः पूरिजस्तत्र ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयीपुरा यथेन्द्रो विजयीपुरा यथेन्द्रो विजयीपुरा यथेन्द्रो विजयीपुरा दो पार्ट एक साथ। सहत्वा राक्षसान् सर्वान् यज्ञज्ञान रघुनंदनः सहत्वा राक्षसान् सर्वान् यज्ञज्ञान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयीपुरा ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयीपुरा पूरा श्लोक। सहत्वा राक्षसान् सर्वान् यज्ञज्ञान रघुनंदनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयीपुरा सहत्वा राक्षसान् सर्वान् यज्ञज्ञान् ऋषिभिः पूजितस्तत्र विजयीपुरा यथेन्द्रो विजयीपुरा। अभी हम ट्यून में सीखेंगे। सहत्वा राक्षसान् सर्वान् सहत्वा राक्षसान् सर्वान् सहत्वा राक्षसान् सर्वान् सहत्वा राक्षसान् सर्वान् यज्ञज्ञान रघुनंदनः यज्ञज्ञान् रघुनन्दनः यज्ञज्ञान रघुनंदनः यज्ञज्ञान् रघुनन्दनः ऋषिभिः पूजितस्तत्र ऋषिभिः पूजितस्तत्र ऋषिभिः पूजितस्तत्र ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयीपुरा यथेन्द्रो विजयीपुरा यथेन्द्रो विजयीपुरा यथेन्द्रो विजयीपुरा सहत्वा राक्षसान् सर्वान् यज्ञज्ञान रघुनंदनः राक्षसान् सर्वान् यज्ञज्ञान् रघुनन्दनः सहत्वा राक्षसान् सर्वान् यज्ञज्ञान रघुनंदनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयीपुरा ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयीपुरा ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयीपुरा ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयीपुरा पूरा श्लोक। सहत्वा राक्षसान् सर्वान्
यज्ञज्ञान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयी पुरा सहत्वा राक्षसान् सर्वान् सर्वान् यज्ञान् रघुनन्दनः पूजितस्तत्र यथेन्द्रो विजयी पुरा सहत्वा राक्षसान् सर्वान् यज्ञज्ञान् रघुनन्दनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयी पुरा सहत्वा राक्षसान् सर्वान् पुरा। तीसरा श्लोक। विश्वामित्रः सरामस्तु, इधर शब्द अलग है, सरामस्तु, स धर्मात्मा वहां लिखा है, उसकी जगह में सरामस्तु श्रुत्वा जनक भाषितम् वत्स राम धनुः पश्य इति राघवम् अब्रवीत्। ये श्लोक 1.67.12 पहले बाल कांड में 67th चैप्टर 12th वर्स। विश्वामित्र सरामस्तु okay, sa dharmatma to be replaced as sa ramastu. Okay, Shrutva janaka bhashitam vatsa rama dhanu pashya iti raghavam abravit. दो पार्ट। विश्वामित्र स रामस्तु श्रुत्वा जनक भाषितम्। वत्स राम धनु पश्य इति राघवम् अब्रवीत्। पूरा श्लोक। विश्वामित्र स रामस्तु श्रुत्वा जनक भाषितम् वत्स राम धनु पश्य इति राघवम् अब्रवीत्। विश्वामित्र स रामस्तु श्रुत्वा जनक भाषितम् वत्स राम धनु पश्य इति राघवम् अब्रवीत्। ट्रांसलेशन देखेंगे। विश्वामित्र, the personification of Dharma, after hearing the words spoken by Janaka, told, "Child Rama, please see this bow." We cannot understand the relevance of this unless we read the entire chapter आगे पीछे. Okay, this is mainly for गायत्री से लेने के लिए ये श्लोक सब सिलेक्ट किया है. Not that these are important shlokas, etc. Just to form Gayatri mantra out of Ramayana. Let us learn this in the tune. Vishwamitra Saramastu Vishwamitra Saramastu विश्वामित्र स रामस्तु
श्रुत्वा जनकभाषितम् श्रुत्वा जनकभाषितं जनकभाषितम् श्रुत्वा जनकभाषितम् श्रुत्वा जनकभाषितम् वत्स रामधनुपश्य वत्सरामादनुष्पश्य वत्स रामधनुपश्य वत्सरामादनुपश्य राघवम् अब्रवीत् इति राघवम् राघवम् अब्रवीत् अब्रवीत् इति राघवम् अब्रवीत् इति राघवम् अब्रवीत् दो पार्ट विश्वामित्र स रामस्तु श्रुत्वा जनकभाषितम् विश्वामित्रसदरामस्तु श्रुत्वा जनकभाषितम् भाषितम् विश्वामित्र स रामस्तु श्रुत्वा जनकभाषितम् विश्वामित्रसदरामस्तु श्रुत्वा जनकभाषितम् वत्स रामधनुपश्य इति राघवम् अब्रवीत् रामादनुपश्य राघवम् अब्रवीत् विश्वामित्र स रामस्तु श्रुत्वा जनकभाषितम् विश्वामित्रसरामस्तु जनकभाषितम् भाषितम् विश्वामित्र स रामस्तु श्रुत्वा जनकभाषितम् विश्वामित्रसदरामस्तु श्रुत्वा जनकभाषितम् वत्स रामधनुपश्य इति राघवम् अब्रवीत् वत्सरामधनुपश्य इति राघवम् अब्रवीत् वत्स रामधनुपश्य इति राघवम् अब्रवीत् रामादनुपश्य इति राघवम् अब्रवीत् पूरा श्लोक विश्वामित्र स रामस्तु श्रुत्वा जनकभाषितम् वत्स रामधनुपश्य इति राघवम् अब्रवीत् विश्वामित्रसदरामस्तु श्रुत्वा जनकभाषितम् वत्सरामधनुपश्य इति राघवम् अब्रवीत् विश्वामित्र स रामस्तु श्रुत्वा जनकभाषितम् वत्स रामधनुपश्य इति राघवम् अब्रवीत् विश्वामित्रसदरामस्तु श्रुत्वा जनकभाषितम् वत्सरामधनुपश्य इति राघवम् अब्रवीत्। आज सीखा हुआ तीनों श्लोक का एक बार रिवीजन होगा मेरे से, ध्यान से सुनना। All these shlokas are from Balakanda of Ramayana. There are 3 verses total. All the 3 I will chant. Tapasvadhyaya niratam tapasvi vagvidamvaram naradam paripapracha valmikir muni pungavam sahatva rakshasan sarvan यज्ञज्ञान रघुनंदनः ऋषिभिः पूजितस्तत्र यथेन्द्रो विजयी पुरा विश्वामित्र स रामस्तु श्रुत्वा जनकभाषितम् वत्स रामधनुपश्य इति राघवम् अब्रवीत्. Tomorrow we will take verses from Ayodhya Kand. Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna,
कृष्ण कृष्ण हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम हरे हरे राम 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 हरे हरे राम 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 हरे